अथ श्री विष्णु कवच स्तोत्रम्। हरिश्चन्द्रः ब्रह्मान् श्री विष्णु कवचम् कीदृशं किं प्रपालकम् केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः। हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्री विष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादो कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ओम अस्य श्री विष्णु कवच स्तोत्र महामंत्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोदभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरशीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजाम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्री विष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्री विष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः।
हरीशचन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजाम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः। हरीशचन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे
गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोदभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरशीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजाम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलाः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्री विष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्री विष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः। हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्री विष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः।
ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोदभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परम् त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितं सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितं कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम् ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं
वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरशीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजाङ्गी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलाः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम् ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं
शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरशीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजाम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परम् त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरशीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजाम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे
श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोदभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः
उरु पातु त्रिविक्रमाः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययाः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनाः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनाः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनाः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनाः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधि आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलाः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवाः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परम् त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोदभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमाः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययाः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनाः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः
भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णु कवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णु कवचं दिव्यं रहस्यं सर्वगोपितां सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितां कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोदभासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरशीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः
आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भुर्वो मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलाः पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्। हरिश्चन्द्रः ब्रह्मान् श्रीविष्णुकवचं कीदृशं किं प्रपालकं केनोक्तं कर्षिछन्दः दैवतं कीदृशं मुने अगस्त्यः हरिश्चन्द्र प्रवक्ष्यामि शृणुष्वावहितोऽधुना श्रीविष्णुकवचं दिव्यं रहस्यं सर्वगोपितं सृष्ट्यादौ कमलस्थाय ब्रह्मणे हरिणोदितं कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदाम्। ॐ अस्य श्री विष्णुकवच स्तोत्र महामन्त्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सारंगभृत् सदा पादौ पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु मवाव्ययः पातु नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निर्केसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्याननासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचना भुर्वो मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलाः
पिशाचाग्निज्वरेभ्यो माम् आपाद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णु कवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्। एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिषु सन्ध्यं य पठेत् शुद्धं सर्वत्र विजयी भवेत्।